ॐ श्री दुर्गाय नमः। दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वरवाच शतनाम प्रक्षामि शृणुष्य कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भव प्रीता भवानी भव मोचनी आर्या दुर्गा ज्या चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चंडघंटा महातपा मनोबुद्धिरहंकारा चितरूपा चिता चिति सर्वमंत्रमयी सत्या सत्यानंद स्वरूपिणी अनंता भाविनी भाव्या भव्या भव्या सदा गति सांभवी देवमाता च चिंतारत्न प्रिया सदा सर्वविद्या दक्ष कन्या दक्ष यज्ञ विनाशनी अपर्णा नीकवर्णा च पाटला पाटलावती पट्टांबर परिधाना कलमंजीर रंजनी अमय विक्रमा क्रूरा सुंदरी सुर सुंदरी वन दुर्गा च मातांगी मतंग मुनि पूजिता ब्राह्मणी मायश्री चैंद्री कौमारी वैष्णवी तथा चामुंडा चैव वाराही लक्ष्मीश्च पुरुषाकृति विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंभ शुंभहनिनी महिषासुर मर्दिनी मधुकैटवहंत्री च चंडमंडमनाशिनी सर्वासुर विनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्र धारिणी तथा अनेक शस्त्रहस्ता च अनेकास्त्र अस्य धारिणी कुमारी चैक कन्या च कैशोरी यवतीयति अप्रौढ़ा चैव प्रौढ़ा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोर रूपा महाबला अग्निज्वाला रौद्रमुखी काली रात्रि अष्टपश्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं प्रपठे नित्यं दुर्गाणां शताष्टकम्। नासदं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव च चतुर्वर्ग तथा चान्ते लभेन् मुक्तिं च शाश्वतीं कुमारीं पूजयित्वा तु ध्यायता देवीं सुरेश्वरीं पूज्येत परया भक्त्या पठेनां शताष्टकं तस्य सिद्धिर्भवेत् देवी शर्वैः सुरवरैरपि राजनो दास्तां यान्ति राज्यश्रियं वा पुण्यात्। गोरोचनालक्तकुङ्कुम मेन सिन्दूर कर्पूर मधुत्रेण विलक्ष्यन्त्रं विधना विदज्ञो भवेत् सदा धार्यते पुरारी। भौमावास्या निशा मग्रे चंद्रे सद्भिषां गते विलक् प्रपठेत स्तोत्रं स भवेत् संपदां पदम्। इति श्री विश्वसारतंत्रे दुर्गाष्टोत्तरशतनाम स्तोत्रं समाप्तम्।